कस्मिंश्चित् अधिष्ठाने मन्थरकः नाम मौलिकः प्रतिवसति स्म। तस्य कदाचित् पथकर्माणि कुर्वतः सर्वपथकर्मकाष्ठानि भग्नानि। ततः स कुठारम् आदाय परिभ्रमन् समुद्रतटं प्राप। स च समुद्रतटं यावत् धमन् प्रयातः। ततः च तत्र शिंशपादपः तेन दृष्टः। ततः चिन्तितवान्, महान् अयं वृक्षः दृश्यते। तत् अनेन कर्तितेन प्रभूतानि पथकरणकृत्यानि भविष्यन्ति इति अवधार्य तस्य उपरि कुठारम् उत्क्षिप्तवान्। अथ तत्र वृक्षे कश्चित् व्यन्तरः समाश्रितः आसीत्। अथ तेन अभिहितम्, भोः, मत् आश्रयः अयम्। पादपः सर्वथा रक्षणीयः, यतः अहम् अत्र महासौख्येन तिष्ठामि। समुद्रकल्लोलस्पर्शनात् शीतवायुना अपि आयितः कौलिकः आह, भोः, किम् अहं करोमि? दारुसामग्रीं विना मे कुटुम्बं बुभुक्षया पीड्यते। तस्मात् अन्यत्र शीघ्रं गम्यताम्। अहम् एनं कर्तयिष्यामि। व्यन्तरः आह, भोः, तुष्टः तव अहम्। तत् प्रार्थयताम् अभीष्टं किञ्चित्। कौलिकः आह, यदि एवं तत् अहं गत्वा स्वमित्रं स्वभार्यां च पृष्ट्वा गमिष्यामि। ततः त्वया देयम्। अथ तथा इति प्रतियाते व्यन्तरेण स कौलिकः प्रहृष्टः स्वगृहं प्रति निवृत्तः। यावत् अग्रे गच्छति तावत् ग्रामप्रवेशे निजसुहृदं नापितम् अपश्यत्। ततः तस्य व्यन्तरवाक्यं निवेदयाम् आस, यत् अहो मित्र, मम कश्चित् व्यन्तरः सिद्धः। तत् कथय, किं प्रार्थयामि? अहं त्वां प्रष्टुम् आगतः। नापितः आह, भद्र, यदि एवं तत् राज्यं प्रार्थय येन त्वं राजा भवसि। अहं त्वत् मन्त्री। द्वौ अपि इह सुखम् अनुभूय परलोके सुखम् अनुभवावः। उक्तं च राजा व्यायपरः नित्यम् इह कीर्तिम् अवाप्य च। तत्प्रभावात् पुनः स्वर्गे स्पर्धेते त्रिदशैः सह। कौलिकः आह,
अस्ति एतत्परं तथापि गृहिणीं पृच्छामि। प्रिये, अद्य अस्माकं कश्चित् व्यन्तरः सिद्धः। स वाञ्छितं प्रयच्छति। तत् अहं त्वां प्रष्टुम् आगतः। तत् कथय, किं प्रार्थयामि? एष तावन् मम मित्रः नापितः वदति एवं यत् राजं प्रार्थय। सा आह, त्वं तावत् एकं पटं नित्यम् एव निष्पादयसि। तेन सर्वा व्यायशुद्धिः सम्पद्यते। इदानीं त्वम् आत्मनः अन्यत् बाहुयुगलं द्वितीयं शिरश्च प्रार्थय येन पटद्वयं सम्पादयसि पुरतः पृष्ठतः च। एकस्य मूल्येन गृहे यथा पूर्वं व्ययः शुध्यति, द्वितीयस्य मूल्येन क्रियन्ते। एवं सौख्येन स्वजातिमध्ये श्लाघ्यमानस्य कालो यास्यति। लोकद्वयस्य उपार्जना भविष्यति। सोऽपि तत् आकर्ण्य प्रहृष्टः प्राह, साधु भार्ये साधु, युक्तम् उक्तं भवत्या। यदि मया ईप्सितं प्रयच्छसि तत् देहि मे द्वितीयं बाहुयुगलं शिरश्च। एवम् अभिहिते तत् क्षणात् एव द्विशिरश्चतुर्बाहुः च संजातः। ततः हृष्टमाना यावत् गृहम् आगच्छति तावत् लोकैः राक्षसः अयम् इति मन्यमानैः रक्तपाषाणप्रहारैः ताडितः मृतः च। अतोऽहं ब्रवीमि, यत्नेन सर्वकार्याणि सफलानि भविष्यन्ति। लोभेन मनुष्यलोके नित्यं नाशम् आनीयते।